ब्रह्मेन्द्ररुद्रमुनिमोहनशीललोलां चण्डीं समस्तमूर्तिसुरमनेकरूपां प्रातर्भजामि भजतामभिलार्थधात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धनविमोचनहेतुभूतां मायां परां समाधिगम्य परस्य विष्णोः। ॐ नमश्चण्डिकायै। मातर्मे मधुकैटभोग्रमहिष प्राणापहारोद्यमे हेलानिर्जितधूम्रलोचनवधेः चण्डमुण्डार्दिनी निःशीशीकृतरक्तबीजधनुजे नित्ये निशुम्भापहे शोन्मूलिनी। या धूम्रेक्षणचण्डमुण्डशमनी या रक्तबीजाशनी या शुम्भादिनिशुम्भदैत्यदमनी या सिद्धलक्ष्मीः परा सा चण्डी नवकोटिशक्तिसहितां मां पातु विश्वेश्वरी। ॐ नमश्चण्डिकायै। ॐ श्री दुर्गा सप्तशती प्रथमचरित्रम्। प्रथमचरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः नन्दाशक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वम् ऋग्वेदस्वरूपम् श्रीमहाकाली प्रीत्यर्थम्। ॐ खड्गं चक्रगदेषु चापपरिघां शूलं भुषुण्डीं शिरः शङ्खं सन्दधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृतां यां हन्तुं मधुकैटभौ जलभूतस्तुष्टावसुप्ते हरौ नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकाम्। ॐ ऐं मार्कण्डेय उवाच। सावर्णिः सूर्यतनयो यो मनुः कथ्यथेष्टमः निशामयन्त तदुत्पत्तिं विस्तराद् गदतो मम स्वाहा। चण्डिकायै धन्नमम। महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः सावर्णिस्तनयो रवेः स्वाहा। चण्डिकायै धन्नमम। आरोचिषीन्तरे पूर्वं चैत्रवंशसमुद्भवः सुरथो नाम राजा भूत् समस्ते क्षितिमण्डले स्वाहा। चण्डिकायै धन्नमम। तस्य पालयतः सम्यक् प्रजाः पुत्रानि वौरसान् बभूवुः शत्रवो भूपा कोला विध्वंसिनस्तदा स्वाहा। चण्डिकायै धन्नमम। तस्य तैरभवद्युद्धामति प्रबलदण्डिनः न्यूनैरपि सतैर्युद्धे कोला विध्वंसिभिर्जितः स्वाहा। चण्डिकायै धन्नमम। ततः स्वपुरमायातो निजदेशाधिपो भवत् आक्रान्तस्त महाभागस्तैस्तदा प्रबलारिभिः स्वाहा। चण्डिकायै धन्नमम। नात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः कोशो बलं चापरतं तत्रापि स्वपुरे ततः स्वाहा। चण्डिकायै धन्नमम। ततो मृगया व्याजेन हृतस्वाम्यः स भूपतिः। एकाकी हयमारुह्य जगाम गहनं वनं स्वाहा। चण्डिकायै नमः। तत्राश्रममद्राक्षी द्विजवर्यस्य मेधसः प्रशान्तश्वापदाकीर्णं मुनिशिष्योपशोभितं स्वाहा। चण्डिकायै नमः। तस्थौ कञ्चित् सकालं च मुनिना तेन सत्कृतः इतश्चेतश्च विचरन् तस्मिन् मुनिवराश्रमे स्वाहा। चण्डिकायै नमः। चिन्तयत्तदा तत्र ममत्वाकृष्टमानसः मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि तत् स्वाहा। चण्डिकायै नमः। मत्प्रत्यस्तैरसद्वृत्यै धर्मतः पाल्यते न वा स्वाहा। चण्डिकायै नमः। जाने स प्रधानो मे शूरो हस्ति सदा मदः मम वैरिवशं यातः कान् भोगानुपलप्स्यते स्वाहा। चण्डिकायै नमः। ये ममानुगता नित्यं प्रसादधनभोजनैः अनुवृत्तिं ध्रुवं तेऽद्य कुर्वन्त्यन्यमहीभृतां स्वाहा। चण्डिकायै नमः। सम्यग्व्ययशीलैस्तैः कुर्वद्भिः सततं व्ययं सञ्चितः सोऽति दुःखेन क्षयं कोशो गमिष्यति स्वाहा। चण्डिकायै नमः। एताच्चान्यच्च सततं चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्याशवैश्यमेकं ददर्श सः स्वाहा। चण्डिकायै नमः। पृष्टस्तेन कस्त्वं भो हेतुश्चागमनेऽत्र सशोक इव कस्मात् त्वं दुर्मना इव लक्ष्यसे स्वाहा। चण्डिकायै नमः। कर्ण्यवचस्तस्य भूपतेः प्रणयोदितं प्रत्युवाच सतं वैश्यः प्रश्रयावनतो नृपं स्वाहा। चण्डिकायै नमः। वैश्य उवाच स्वाहा। चण्डिकायै नमः। समाधिर्नाम वैश्योऽहमुत्पन्नो धनिनां कुले पुत्रदारैर्निरस्तश्च धनलोभादसाधुभिः स्वाहा। चण्डिकायै नमः। विहीनश्च धनैर्दारैः पुत्ररादाय मे धनं वनमभ्यागतो दुःखे निरस्तश्चाप्तबन्धुभिः स्वाहा। चण्डिकायै नमः। न पुत्राणां कुशलाकुशलात्मिकां प्रवृत्तिं स्वजनानां च दाराणां चात्र संस्थितः स्वाहा। चण्डिकायै नमः। किन्नु तेषां गृहे क्षेममक्षेमं किन्नु साम्प्रतं स्वाहा। चण्डिकायै नमः। कथं ते किन्नु सद्वृत्ता दुर्वृत्ताः किन्नु मे सुताः स्वाहा। चण्डिकायै नमः। राजोवाच स्वाहा। चण्डिकायै नमः। निरस्तो भवां लुब्धैः पुत्ररादिभिर्धनैः स्वाहा। चण्डिकायै नमः। किं भवत स्नेहमनुभध्नाति मानसं स्वाहा। चण्डिकायै नमः। वैश्य उवाच स्वाहा। चण्डिकायै नमः। एवमेतद्यथा प्राह भवानस्मद्गतं वचः किं करोमि न बध्नाति मम निष्ठुरतां मनः स्वाहा। चण्डिकायै नमः। सन्त्यज्य पितृस्नेहं धनलुब्धैर्निराकृतः पतिस्वजनहार्तं च हार्दितेष्वेव मे मनः स्वाहा। चण्डिकायै नमः। विलोक्यताभ्यां गदितो भगवान् कमलेक्षणः स्वाहा। चण्डिकायै नमः। प्रीतौ स्वस्तव युद्धेन श्लाघ्यस्त्वं मृत्युरावयोः आवाञ्जगन यत्रोर्वे सलिलेन परिप्लुता स्वाहा। चण्डिकायै नमः। ऋषिरुवाच स्वाहा। चण्डिकायै नमः। तथैव भगवता शङ्खचक्रागदाभृता कृत्वा चक्रेण वैच्छिन्ने धगने शिरसीतयोः स्वाहा। चण्डिकायै नमः। एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्या देव्यास्तो भूयः शृणु वदामि ते। ऐं ॐ स्वाहा। चण्डिकायै नमः। स्वस्ति श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे श्रीदेवी माहात्म्ये प्रथमचरित्रादौ महावति मन्त्रम्।